දේව කතා උතුම් ශ්‍රී සම්බුද්ධ ශාසනය නිති සුරකිමින් ශ්‍රීපාදස්ථාන අඩවියේ යහතින් විරාජ්‍යමානව වැජබෙමින් මේ භූමිතලයේ ජීවත්වන සියලුම සත්වයන්ට පිහිට ආරක්ෂාව සලසන්නා වූ ශ්‍රීමත් සුමන සමන් දිව්‍ය රාජානන් වහන්සේගේ අතිශය බලගතු ස්තෝත්‍ර රත්නයක් අද දේවකතා YouTube නාලිකාවෙන් අප ඔබට ලබා දෙනවා. ඔබගේ ජීවිතේ පවතින ඕනෑම ගැටලුවක්, රෝගාබාධයක්, ආර්ථික අපහසුතාවක්, ආදර ගැටලුවක්, මානසික චිත්ත පීඩාවක් දුරු කර ගැනීමට සෝවාන් ඵලලාභී අතිශය සෙනෙහසින් පිරුණු ශ්‍රීමත් සුමන සමන් දිව්‍ය රාජානන් වහන්සේ සිහි කරමින් මෙම ස්තෝත්‍ර රත්නය සංසුන්ව ශ්‍රවණය කරන්න. මහා සංසාර සාගරයේ පීඩා විඳින ලෝක සත්වයාට සදා පිහිට සලසන්නා වූ ශ්‍රීමත් සුමන සමන් දිව්‍ය රාජානන් වහන්සේගේ අසීමිත කරුණා සිනහස මෙම ස්තෝත්‍ර රත්නය ශ්‍රවණය කරන වාරයක් පාසා ඔබට ලැබෙනවා ඒකාන්තයි. गंध पुष्प पुल्लितं विशाल मल्लिका चंपका शोकनाग पूग वृक्ष रंजिता नीलपीत श्वेत वर्ण पक्षी राशि संगता श्री समंत कूट वास देवदान ते सुखम् शीतलाम्बु पूर्णकं तडाग निर्जरं शुभं वातमेघधरिणि पातरम्य भूमिवालुका श्रीसमन्तकूट सौम्य नित्यवास संभवम् श्री समंत दिव्य राजदान सौख्य सौगतम् श्री समंत भद्रलोकनाथ पादलांजनम् सुप्रतिष्ठितारधिक पुण्य श्रद्धा चिंतनम् श्रोतपत्ति मार्ग प्राप्त दिव्य राज वंदितम् शांतिदान कृत्वते समंत देवराजनम् लोकनाथ शासनाय सुप्रतिष्ठितं गतम् लंकादेश क्षीरपल्लवेत बुद्ध पूजनम् श्रीघनाय भक्ति प्रेम प्राप्त दिव्य राजनम् शांति सौख्य रक्षितुं प्रदत्त तीर्थ आतुरम् पक्ष यक्ष राक्ष दर्पनष्ट निर्भयं तीक्ष्णास्य प्रज्ञ सागरस्य वीरकायिकं रागद्वेष मोहनासनत्ति सुमन देवता कायमानसं च रोग पीड भस्मते चिरम् धर्म संगरत्न पूजनाय कर्मणा चित्त प्रीति सागरस्य प्राप्त सुमन देवता शांतिदान कस्य आतुरान नित्य रक्षितम् पाद पद्म श्री नमस्तु वै ददातु श्रायुषम् मोक्षाचार्य दान केश धातु प्रीति सागतम्
इन्द्रनीलज्योतिचैत्यगर्भयं निधानति लङ्कद्वीपपूर्वदेशरक्षिताय निर्मलं शान्तिसौख्यसम्पदां ददातु नित्यदेवता। गन्धपुष्पपुल्लितं विशालशालमल्लिका चम्पकाशोकनागपूगवृक्षरञ्जिता नीलपीतश्वेतवर्णपक्षिराशिसङ्गता श्रीसमन्तकूटवासुदेवदानते सुखम्। शीतलाम्बुपूर्णकं तडागनिर्झरं शुभं वातमेघधरणिपातरम्यभूमिवालुका श्रीसमन्तकूटसौम्य नित्यवाससम्भवं श्रीसमन्तदिव्यराजदानसौख्यसौगतम्। श्रीसमन्तभद्रलोकनाथपादलाञ्जनं सुप्रतिष्ठितारधिकपुण्यश्रद्धाचिन्तनं श्रोतपत्तिमार्गप्राप्तदिव्यराजवन्दितं शान्तिदानकृत्वते समन्तदेवराजनम्। लोकनाथ शासनाय सुप्रतिष्ठितं गतं लङ्कादेश क्षीरपल्लवेत बुद्धपूजनं श्रीघनाय भक्तिप्रेम प्राप्त दिव्यराजनं शान्तिसौख्यरक्षितुं प्रदत्त तीर्थ आतुरम्। दक्षपक्षयक्षराक्षदर्पनष्टनिर्भयं तीक्ष्णास्य प्रज्ञसागरस्य वीरकायिकं राग्धवेषमोहनासनत्तिसुमनदेवता कायमानसञ्चरोगपीडभस्मते चिरम्। बुद्धधर्मसङ्घरत्नपूजनाय कर्मणा चित्तप्रीतिसागरस्य प्राप्तसुमनदेवता शान्तिदानकस्य आतुरान नित्यरक्षितं पादपद्मश्रीनमस्तु वै ददातु श्रायुषम्। मोक्षाचार्यदानकेशधातु प्रीतिसागतम् इन्द्रनीलज्योतिचैत्यगर्भयं निधानति लङ्कद्वीपपूर्वदेशरक्षिताय निर्मलं शान्तिसौख्यसम्पदां ददातु नित्यदेवता। गन्धपुष्पपुल्लितं विशालशालमल्लिका चम्पकाशोकनागपूगवृक्षरञ्जिता नीलपीतश्वेतवर्णपक्षिराशिसङ्गता श्रीसमन्तकूटवासुदेवदानते सुखम्।
शीतलाम्बुपूर्णकं तडागनिर्झरं शुभं वातमेघधरणिपातरम्यभूमिवालुका श्रीसमन्तकूटसौम्य नित्यवाससम्भवम् श्रीसमन्तदिव्यराजदानसौख्यसौगतम् श्रीसमन्तभद्रलोकनाथपादलाञ्जनं सुप्रतिष्ठितारधिकपुण्यश्रद्धाचिन्तनं श्रोतपत्तिमार्गप्राप्तदिव्यराजवन्दितं शान्तिदानकृत्वते समन्तदेवराजनम् लोकनाथ शासनाय सुप्रतिष्ठितं गतं लङ्कादेश क्षीरपल्लवेत बुद्धपूजनं श्रीघनाय भक्तिप्रेम प्राप्त दिव्यराजनं शान्तिसौख्यरक्षितुं प्रदत्त तीर्थ आतुरम् यक्षराक्षदर्पनष्टनिर्भयं तीक्ष्णास्य प्रज्ञसागरस्य वीरकायिकं राग्द्वेषमोहनासनत्तिसुमनदेवता कायमानसं च रोगपीडभस्मते चिरम् धर्मसङ्घरत्नपूजनाय कर्मणा चित्तप्रीतिसागरस्य प्राप्तसुमनदेवता शान्तिदानकस्य आतुरान नित्यरक्षितं पादपद्मश्रीनमस्तु वै ददातु श्रायुषम् मोक्षाचार्यदानकेशधातु प्रीतिसागतम् इन्द्रनीलज्योतिचैत्यगर्भयं निधानति लङ्काद्वीपपूर्वदेशरक्षिताय निर्मलं शान्तिसौख्यसम्पदां ददातु नित्यदेवता गन्धपुष्पपुल्लितं विशालशालमल्लिका चम्पकाशोकनागपूगवृक्षरञ्जिता नीलपीतश्वेतवर्णपक्षिराशिसङ्गता श्रीसमन्तकूटवासुदेवदानते सुखम् शीतलाम्बुपूर्णकं तडागनिर्झरं शुभं वातमेघधरणिपातरम्यभूमिवालुका श्रीसमन्तकूटसौम्य नित्यवाससम्भवम् श्रीसमन्तदिव्यराजदानसौख्यसौगतम् श्रीसमन्तभद्रलोकनाथपादलाञ्जनं सुप्रतिष्ठितारधिकपुण्यश्रद्धाचिन्तनं श्रोतपत्तिमार्गप्राप्तदिव्यराजवन्दितं
कृत्वते समन्तदेवराजनम् लोकनाथ शासनाय सुप्रतिष्ठितं गतं लङ्कादेश क्षीरपल्लवेत बुद्धपूजनम् श्रीघनाय भक्तिप्रेम प्राप्त दिव्यराजनम् शान्ति सौख्य रक्षितुं प्रदत्त तीर्थ आतुरम् दक्षपक्ष यक्ष राक्ष दर्पनष्ट निर्भयम् तीक्ष्णास्य प्रज्ञसागरस्य वीरकायिकम् रागद्वेषमोहनासनत्ति सुमनदेवता कायमानसं च रोगपीडभस्मते चिरम् बुद्धधर्मसङ्घरत्नपूजनाय कर्मणा चित्तप्रीतिसागरस्य प्राप्त सुमनदेवता शान्तिदानकस्य आतुरान नित्यरक्षितम् पादपद्म श्रीनमस्तु वै ददातु श्रायुषम् मोक्षाचार्य दानकेश धातु प्रीतिसागतम् इन्द्रनीलज्योति चैत्यगर्भयं निधानति लङ्काद्वीप पूर्वदेश रक्षिताय निर्मलम् शान्ति सौख्य सम्पदां ददातु नित्यदेवता गन्धपुष्पपुल्लितं विशालशालमल्लिका चम्पकाशोकनागपूगवृक्षरञ्जिता नीलपीतश्वेतवर्णपक्षिराशिसङ्गता श्रीसमन्तकूटवासुदेवदानते सुखम् शीतलाम्बुपूर्णकं तडागनिर्झरं शुभम् वातमेघधरिणि पातरम्यभूमिवालुका श्रीसमन्तकूटसौम्य नित्यवाससम्भवम् श्रीसमन्तदिव्यराजदानसौख्यसौगतम् श्रीसमन्तभद्रलोकनाथ पादलाञ्जनं सुप्रतिष्ठतारधिकपुण्यश्रद्धाचिन्तनं श्रोतपत्तिमार्गप्राप्तदिव्यराजवन्दितं शान्तिदानकृत्वते समन्तदेवराजनम् लोकनाथ शासनाय सुप्रतिष्ठितं गतं लङ्कादेश क्षीरपल्लवेत बुद्धपूजनम् श्रीघनाय भक्तिप्रेम प्राप्त दिव्यराजनम् शान्ति सौख्य रक्षितुं प्रदत्त तीर्थ आतुरम् दक्षपक्ष यक्ष राक्ष दर्पनष्ट निर्भयम्
तीक्ष्णास्य प्रज्ञसागरस्य वीरकायिकम् रागद्वेषमोहनासनत्ति सुमनदेवता कायमानसं च रोगपीडभस्मते चिरम् बुद्धधर्मसङ्घरत्नपूजनाय कर्मणा चित्तप्रीतिसागरस्य प्राप्तसुमनदेवता शान्तिदानकस्य आतुराननित्यरक्षितम् पादपद्मश्रीनमस्तु वै ददातु श्रायुषम् मोक्षाचार्यदानकेशधातु प्रीतिसागतम् इन्द्रनीलज्योतिचैत्यगर्भयं निधानति लङ्कद्वीपपूर्वदेशरक्षिताय निर्मलं शान्तिसौख्यसम्पदां ददातु नित्यदेवता गन्धपुष्पपुल्लितं विशालशालमल्लिका चम्पकाशोकनागपूगवृक्षरञ्जिता नीलपीतश्वेतवर्णपक्षिराशिसङ्गता श्रीसमन्तकूटवासदेवदानते सुखम् शीतलाम्बुपूर्णकं तडागनिर्झरं शुभं वातमेघधरिणिपातरम्यभूमिवालुका श्रीसमन्तकूटसौम्य नित्यवाससम्भवं श्रीसमन्तदिव्यराजदानसौख्यसौगतम् श्रीसमन्तभद्रलोकनाथपादलाञ्जनं सुप्रतिष्ठितारधिकपुण्यश्रद्धाचिन्तनं श्रोतपत्तिमार्गप्राप्तदिव्यराजवन्दितं शान्तिदानकृत्वते समन्तदेवराजनम् लोकनाथ शासनाय सुप्रतिष्ठितं गतं लङ्कादेश क्षीरपल्लवेत बुद्धपूजनं श्रीघनाय भक्तिप्रेम प्राप्त दिव्यराजनं शान्तिसौख्यरक्षितुं प्रदत्त तीर्थ आतुरम् दक्षपक्षयक्षराक्षदर्पनष्टनिर्भयं तीक्ष्णास्य प्रज्ञसागरस्य वीरकायिकम् रागद्वेषमोहनासनत्ति सुमनदेवता कायमानसं च रोगपीडभस्मते चिरम् बुद्धधर्मसङ्घरत्नपूजनाय कर्मणा चित्तप्रीतिसागरस्य प्राप्तसुमनदेवता शान्तिदानकस्य आतुराननित्यरक्षितम् पादपद्मश्रीनमस्तु वै ददातु श्रायुषम्
केशधातु प्रीतिसागतम् इन्द्रनीलज्योतिचैत्यगर्भयं निधानति लङ्कद्वीपपूर्वदेशरक्षिताय निर्मलं शान्तिसौख्यसम्पदां ददातु नित्यदेवता। गन्धपुष्पपुल्लितं विशालशालमल्लिका चम्पकाशोकनागपूगवृक्षरञ्जिता नीलपीतश्वेतवर्णपक्षिराशिसङ्गता श्रीसमन्तकूटवासुदेवदानते सुखम्। शीतलाम्बुपूर्णकं तडागनिर्झरं शुभं वातमेघधरिणिपातरम्यभूमिवालुका श्रीसमन्तकूटसौम्य नित्यवाससम्भवं श्रीसमन्तदिव्यराजदानसौख्यसौगतम्। श्रीसमन्तभद्रलोकनाथपादलाञ्जनं सुप्रतिष्ठितारधिकपुण्यश्रद्धाचिन्तनं श्रोतपत्तिमार्गप्राप्तदिव्यराजवन्दितं शान्तिदानकृत्वते समन्तदेवराजनम्। लोकनाथ शासनाय सुप्रतिष्ठितं गतं लङ्कादेश क्षीरपल्लवेत बुद्धपूजनं श्रीघनाय भक्तिप्रेम प्राप्त दिव्यराजनं शान्तिसौख्यरक्षितुं प्रदत्त तीर्थ आतुरम्। दक्षपक्षयक्षराक्षदर्पनष्टनिर्भयं तीक्ष्णास्य प्रज्ञसागरस्य वीरकायिकं राग्धवेषमोहनासनत्तिसुमनदेवता कायमानसं च रोगपीडभस्मते चिरम्। बुद्धधर्मसङ्घरत्नपूजनाय कर्मणा चित्तप्रीतिसागरस्य प्राप्तसुमनदेवता शान्तिदानकस्य आतुरान नित्यरक्षितं पादपद्मश्रीनमस्तु वै ददातु श्रायुषम्। मोक्षाचार्यदानकेशधातु प्रीतिसागतम् इन्द्रनीलज्योतिचैत्यगर्भयं निधानति लङ्कद्वीपपूर्वदेशरक्षिताय निर्मलं शान्तिसौख्यसम्पदां ददातु।